ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे तत्र अस्माभिः सर्वादौ आद्यन्तपदे कस्मिन् इति सूत्रगतः विचारः कृतः। तत्र व्याख्यायां भाष्यकारेण आद्यन्तवदिति अपनीय व्यपदेशिवत् इति सूत्रे निवेशनीयं। तस्मात् व्यपदेशिवदे कस्मिन् इति परिभाषा तत्र वक्तव्या, अथवा इदं सूत्रं व्यपदेशिवद्भावेन इति स्वरूपेण वक्तव्यम् इति तत्र याय इत्यादिषु धुग् धुक् इत्यादिषु च प्रयोजनं तत्र व्यपदेशिवद्भावस्य साधितम्। किञ्च अभ्याम् इत्यत्र एकस्मिन् अकारे एव अन्तवद्भावस्यापि अतिदेशं कृत्वा अन्तवद्भावस्य अतिदेशं विधाय तत्र आभ्याम् इति सुपिच इत्यनेन दीर्घे सति रूपम् अस्माभिः साधितं। ततश्च तत्र तृतीया बहुवचने भिसः ऐस आदेशः मा भूत्, तदर्थं तस्य कश्चन निषेधः तत्र आरब्धः नेदमदसोरकोः इति। तस्य अर्थः अस्माभिः दृष्टः। अककारयोः इदमदसोः भिसः ऐस् न स्यात् इति। ततः ऐसादेशे निषिद्धे एत्वविधाने च सति एभिः इति रूपं साधितं। ततः चतुर्थीविभक्तेः एकवचने तत्र सर्वनाम्नः स्मै इति आदेशात् तत्र परत्वात् अनादेशः अर्थात् अनाप्यकः इत्यनेन अनादेशः भवति प्राप्यमाणः। सः अनादेशः यदि प्रवृत्तः तर्हि विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति कृत्वा पुनः तत्र स्मै इति आदेश एव न स्यात् इति कृत्वा तत्र पठितं तत्र नित्यशास्त्रस्य परत्वादपि बलवत्वं स्मारयता ग्रन्थकारेण तत्र अस्मै इति रूपसिद्धिः कृता दर्शिता। तत्र उक्तं नित्यत्वात् ङेः स्मै, पश्चात् हलिलोपः अस्मै इति रूपं तत्र अस्माभिः साधितम्। अत्र विशिष्टश्च विचारः अस्माभिः कृतः। ततः तत्र अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु इत्यादीनि अन्यानि अपि रूपाणि इदं शब्दसम्बन्धीनि अथवा इदम् इति शब्दः येषां मूलशब्दः भवति तस्य रूपाणि इमानि सर्वाण्यपि तत्र अस्माभिः सुसाधितानि। तदनन्तरं तत्र इदम् इति शब्दः नैव अयम् इदम् इति शब्दः अथवा इदमिति प्रातिपदिकम्, अर्थात् एतत् इदम् इति यत् प्रातिपदिकम् अस्ति तत् ककारयुक्तं यदा भवति तदा तत्र रूपाणि कीदृशानि भवन्ति, क्व कीदृशश्च व्यत्यासो भवति इति तदर्थं ककारयोगे त्विति इति मूले कश्चन तत्र विचारः आरब्धः वर्तते, अथवा काचित् विशिष्टा वार्ता अधुना ककारसहितविषये आरब्धा वर्तते इदं शब्दस्य। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। येषामिति आमि तदाद्यत्वं पररूपत्वं सुट् हलिलोपः एत्वषत्वे
अस्मिन्निति अत्वं पररूपत्वं स्मिन् हलिलोपश्चेति भावः एष्विति अत्वं पररूपत्वं हलिलोपः एत्वषत्वे इति भावः ककारयोगे त्विति एतावान् भागः व्याख्यायाः अस्माभिः तत्र गते पाठे पठितः। मित्राणि, अधुना तावत् अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य अयं 14 पाठः अग्रे भवति तत्र आरब्धः। तत्र कथयति व्याख्याता ककारयोगे त्विति एतदनन्तरं पश्यामः। अव्ययसर्वनाम्नामकच् प्राक्टेः इत्यनेन इदं शब्दस्य अकचि सतीत्यर्थः। अकचिति प्रत्ययः अज्ञाते कुत्सिते इत्यादिषु अर्थेषु भवति। तदिदं वयं सूत्रं तद्धितेषु अग्रे पठिष्यामः। किमुक्तम्? इदं शब्दस्य अकचि सतीत्यर्थः। रूपं साध्यते अयकम्। तर्हि इदम् इति शब्दे टिभागः कः इति चेत् इदम् इत्यत्र अम् इति टिभागो भवति। तस्मात् पूर्वम् आगत्य अयम् अकच् इति प्रत्ययः तिष्ठति टेः पूर्वम्। अकचः अक् इति अवशिष्यते। अतः इद् अक् अम् इदकम् इति प्रातिपदिकम् अत्र अकचसहितं भवति सिद्धम्। कथयति अकचि सति निष्पन्नस्य इदकं शब्दस्य, नाम इदकम् इति योऽयं शब्दः अस्माकं पुरतः लब्धः वर्तते। कथयति तन्मध्यपतितन्यायेन, नाम अकच् प्रकृते इदम् इति शब्दस्य मध्ये पतितः वर्तते। अतः तन्मध्ये तद्ग्रहणेन गृह्यते इति कश्चन न्यायः। नाम यदि कश्चन कस्यचित् मध्ये अथवा केषाञ्चन मध्ये पतितः वर्तते तर्हि तस्य पृथक्तया ग्रहणं न, सः तद्ग्रहणेन एव गृह्यते यद्ग्रहणेन यस्मिन् अयं पतितः भवति। यथा इदं शब्दः तस्मिन् अयं पतितः, तर्हि अकचसहितस्यापि इदम् इत्येव व्यवहारः। श्रोतुम् इदकम् इति भासते। सम्यक्। कथयति तन्मध्यपतिन्यायेन इदमो महा इति सूत्रम् अस्माभिः पूर्वं पठितं। कथयति इत्यादाविदङ्ग्रहणेन, नाम इदमो मः इत्यत्र इदं शब्दः गृहीतः वर्तते। अतः एतेन इदं शब्देन तत्र ककारसहितस्यापि ग्रहणं भविष्यति। इत्यादौ इदङ्ग्रहणेन ग्रहणात्, यथा इदं शब्दस्य मध्ये अयम् अकच् तत्र आगत्य पतितो वर्तते। अतः मत्वादिकमिति भावः। अतः तत्र त्यदाज्यत्वं प्राप्तं भवति, परन्तु त्यदाज्यत्वं प्रबाध्य प्रकृते अस्य इदमो मः इत्यनेन मस्य म एव विधीयते। यथा च अस्माभिः अयम् इति रूपसाधनवेलायां पठितं। समीचीनं। तर्हि तत्र सुप्रत्यये परतः इदक इदकं सु इति स्थितिः भवति। इदकं सु इति। ततः अनाप्यकः इति हलिलोपः इति नेदमदसोरकोः इति च नेह प्रवर्तते। नाम एते त्रयः विधयः तु अत्र नसुतरां प्रवर्तन्ते। कुतः? ककारयोगे तन्निषेधात् इति। यतोहि सर्वत्रापि अकोः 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 नेदमदसोरकोः अनाप्यकः अकः इत्युक्तं, तस्य हलिलोपः इत्यत्रापि प्रवृत्तिः भवति अकः इति। सम्यक्। अतः तत्र ककारसहितस्य तु एतत्सूत्रत्रयेण कृतं यत् कार्यं तद् नैव प्रवर्तते सुतराम्। सम्यक्। आम्, अन्यत् कार्यं यद् वर्तते तत्तु प्रवर्त्स्यति एव। यथा इदमो मः इति एकं, यतः तत्र ककारसहितस्य कश्चन निषेधः नोक्तः वर्तते। किञ्च
तत्र इदोय पुंसि तस्यापि प्रवृत्तिः भविष्यत्येव। किमुक्तम्? इदमः इदः अय स्यात् सौ पुंसि, एवं खलु? तर्हि प्रकृते अस्माकं सविधे स्थितिः लब्धा वर्तते। इदकं सु, इद् इत्यस्य अय आदेशः भवति इदोय पुंसि। अय अकं सु, अय अकम् अयकं सु, सु इत्यस्य लोपः भवति, यथा अयम् इत्यत्र लोपः कृतः। अतः अयकम् इति रूपं प्रथमाविभक्तेः एकवचने सिद्धं भवति, अकत्सहितम् इति भावः। सम्यक्? आम्, तर्हि का आसीत् पङ्क्तिः? आम्, अनाप्यकः इति हलिलोपः इति नेदमदसोरकोः इति जनेः प्रवर्तते ककारयोगे तन्निषेधादित्याशयेन आह इमकेन इति। इमकेन इति आमां, नाम एतत् सूत्रत्रयेण यद्यत् कार्यं कृतं तदत्र न प्रवर्तते। एतत् सूत्रत्रयस्य च प्रवृत्तिः तत्र टापि परतः भवति अथवा आपि परतः भवति। टापि अर्थात् टा इत्यतः आरभ्य टा भ्यां भिस् इत्यत्र यः टा श्रूयते तस्य आप् इत्येवं रीत्या निर्देशः अनाप्यकः इत्यत्र खलु अस्माभिः पठितः। अतः प्रकृते अत्र यः एषः आप् इति वर्तते, नाम टा इत्यतः आरभ्य सुप् इति विभक्तिं यावदेव यावन्ति कार्याणि उक्तानि अनाप्यकः हलिलोपः नेदमदसोरको इति सूत्रत्रयेण पूर्वं तन्न अत्र प्रवर्तते इति तावदेव। प्रथमायां द्वितीयायां च तु तेषां सम्बन्धः एव नास्ति। सम्यक्। ततः साक्षात् एषः तु तृतीयान्तस्य विषयं कथयति, परन्तु अस्माभिः ततः पूर्वं प्रथमविभक्तिद्वये यद्यद्रूपं सिद्धं तद्विषयेपि किञ्चित् अत्र भवेत् साधनीयम्। अतः तत्र प्रथमाविभक्तेः द्विवचने यद्रूपं दृश्यते इमकौ तत्रापि सिद्धिः किञ्चित् स्मरणीया। एवं तत्र द्विवचने इमौ इति रूपम् अस्माभिः साधितम्। अकचि सति इमकौ इति रूपं भविष्यति, तावदेव। तत्र नाम द्विवचने इदम् औ इति किल। अकच् इदकम् औ इत्यदादिनामः इदक औ, समीचीनं। पररूपम् इदक औ, सम्यक्। तदनन्तरं दश्च इति सूत्रं पठितं खलु, तेन सूत्रेण दकारस्य मकारः भवति। इमक औ मेलनेन इमकौ बहुवचने तत्र इमे इति रूपं साधितं, प्रकृते इमके इति रूपं भविष्यति। दश्च इत्यनेन दकारस्य स्थाने मकारः भविष्यति। इमके। द्वितीयाविभक्तेः एकवचने यथा इमं साधितं तद्वत् इमकं भविष्यति। अत्रापि दकारस्य स्थाने मकारः भवति, यतोहि दश्च इत्यनेन सूत्रेण तत्र उच्यते इदमो दस्यमः स्यात् विभक्तौ इति। अतः इमकं द्वितीयाविभक्तेः एकवचने, द्विवचने पूर्ववत् यथा प्रथमाविभक्तेः द्विवचने साधितं तद्वत् अत्र इमकौ इति रूपं, बहुवचने इमान् इति रूपं यथा साधितं तद्वत् इमकान्, नाम अकचि सति इमकान् इति रूपं तत्र सिद्धं भवति। सम्यक्। तृतीयाविभक्तेः एकवचनादारभ्य व्याख्याता तत्र कथयन्नस्ति इमकेन इमकाभ्याम् इत्यादि। नाम प्रकृते तत्र किं रूपं साधितम् अस्माभिः? इदम् इति शब्दस्य नाम अकचरहितस्य किं रूपं साधितम्? अनेन। तत्र किं किं कार्याणि, कानि कानि कार्याणि कृतानि? तत्र इद् इत्यस्य लोपः कृतः नैव,
इद् इत्यस्य अनादेशः कृतः अनाप्यकः इत्यनेन, अतः अन टा तस्य इनादेशः अन इन अनेन इति साधितं। परन्तु तत्र अकः इत्युक्तं, नाम ककाररहितस्य एव इदम् इति शब्दस्य विषये सा व्यवस्था भवति, न तु अत्र। सम्यक्। अत्र तु तदेव अकच भविष्यति। इदम् इति शब्दः खलु, इमकम् इदमकम् एवं खलु, क्षन्तव्यः, इदकम् इति, इदकम् इति भविष्यति। इदकं टा तदा त्यदाद्यत्वम्, त्यदाद्यत्वं पररूपं च, इदक टा इदक इन, तदनन्तरं दश्च इत्यनेन मकारस्य लोपः भवति। यतः दकारः अस्ति चेत् तस्य मत्वं भविष्यत्येव। अनाप्यकः इत्यस्य तु प्रवृत्तिः नास्ति, अन्यथा अनादेशः भवति स्म। परन्तु अनादेशे सति तु अनकेन इति अनिष्टं रूपं भवति स्म, तत्तु नापेक्षितम्। अतः इमकेन इत्येव रूपं भवति। द्विवचने अपि दश्च इत्यनेन मत्वं भविष्यति, अतः इमकाभ्याम् इति भविष्यति, आभ्याम् इति न भविष्यति, अर्थात् हलिलोपः इति न भविष्यति। हलिलोपः इत्यनेन इद् इत्यस्य लोपः न भविष्यति। तर्हि इद् इत्यस्य लोपः यदि नास्ति तर्हि तत्र विद्यमानस्य दकारस्य मकारादेशस्तु भविष्यत्येव। समीचीनं। ततः इत्यादीति अन्यानि अपि रूपाणि एवमेव साधनीयानि। बहुवचने किं रूपं स्यात्? पूर्वं किं साधितम्? एभिः, एवं किल। हलिलोपः इत्यनेन इद् इत्यस्य लोपः कृतः खलु, तत्रापि अत्र न भविष्यति। तर्हि अत्र इमक भिस्, सम्यक्। इमक भिस् इत्यवस्थायां प्रकृते भिसः स्थाने ऐसादेशः अपि भविष्यत्येव। यतः प्रकृते तत्र सत्यं न, पूर्वं तु भिसादेशस्य अतो भिसः ऐसादेशः कुतः न जातः? नेदमदसोरकोः। सत्यं सत्यं सत्यं। प्रकृते नेदमदसोरकोः इत्यस्य प्रवृत्तिः न भविष्यति, अतः तत्रापि अकोः इत्येव उक्तम्। अतः प्रकृते तत्र इमकैः नाम ऐसादेशः भविष्यत्येव। इमकैः इति बहुवचने रूपं। तर्हि तृतीया कथम्? इमकेन इमकाभ्याम् इमकैः। तदेव व्याख्यात्रापि इदं रूपं दत्तं वर्तते, इमकैः। चतुर्थी विभक्तेः एकवचने कथयति इमकस्मै। पूर्वं किं साधितं रूपम्? अस्मै। हलिलोपः न भविष्यति तावदेव, तत्र अकः इति अनुवर्तनात् अथवा अकः इति प्रतिषेधात् इमकस्मै इति रूपं भवति। तदनन्तरं बहुवचने तत्र पूर्वं साधितम् एभ्यः, अत्र हलिलोपः न भविष्यति, अतः इमकेभ्यः। दश्च इति तु सर्वत्र भविष्यति, इमकस्मै इत्यत्रापि, इमकैः इत्यत्रापि, इमकेभ्यः इत्यत्रापि। यतोहि दकारः अस्ति चेत् दश्च इत्यनेन मत्वं तु भविष्यत्येव इति। ततः तत्र इमकस्मात् तत्र सत्यं पञ्चमी विभक्तिः वर्तते। अत्रापि हलिलोपः न भविष्यति। अस्मात् इति खलु कुर्मः स्म, सत्यं हलिलोपः न भविष्यति। अतः दकारस्य दश्च इत्यनेन मत्वमेव भविष्यति अकचि सति। अतः इमक ङसि भवति, तस्य स्थाने स्मादादेशः भवति। इमकस्मात् इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः द्विवचने इमकाभ्यां पूर्ववत्, बहुवचने भ्यसि सति इमकेभ्यः। षष्ठीविभक्तेः एकवचने इमकस्य, अत्रापि हलिलोपः इति न भविष्यति, अतः दश्च इत्यनेन दकारस्य मकारः। इमकस्य मूलशब्दस्तु सर्वत्र
इदकम् इत्येव वर्तते इत्यपि वयं जानीमः, यतोहि अकच् प्रसङ्गे एषा चर्चा अस्माभिः क्रियमाणा वर्तते। द्विवचने ओस् प्रत्ययः भवति, तत्रापि नाम अनाप्यकः इत्यस्य प्रवृत्तिः न भविष्यति अकः इति उक्तत्वात्, अतः दकारस्य दश्चैत्यनेन मत्वं भविष्यति, इमकयोः इति रूपं भविष्यति। बहुवचने इमकेषां, तत्रापि तदेव हलिलोपः इत्यस्य प्रवृत्तिः न भविष्यति, अतः इमकेषां सर्वेषाम् इति वत् रूपं भविष्यति, त्यदाद्यत्वादिकं सर्वं कृत्वा। सप्तमी विभक्तेः एकवचने इमकस्मिन्, पूर्वम् अस्मिन् इति आसीत्, हलिलोपः अधुना न प्रवर्तते। द्विवचने पूर्ववत् इमकयोः, बहुवचने इमकेषु, तत्र आसीत् एषु, अर्थात् तत्र हलिलोपः इत्यस्य प्रवृत्तिः जाता, प्रकृते तु हलिलोपः न भविष्यति अकः इति निषेधबलात्, अतः इमकेषु इति च रूपं तत्र भविष्यति सप्तमी बहुवचने। एवञ्च अकः अथवा अकोः, अकः अर्थात् अनाप्यकः हलिलोपः, हलिलोपः इत्यत्रापि अकः इत्यस्य अनुवर्तनं भवति। अकोः अर्थात् नेदमदसोरकोः, नेदमद न इदमदसोः अकोः, तत्र अकोः इत्यस्य च इदं फलं भवति। इमानि अकच सहितानि रूपाणि किञ्चित् तत्र वैलक्षण्यं भिन्नतां वा भजन्ते इदम् इति शब्दस्य रूपाणाम् अपेक्षया। समीचीनम् इति एतावन्तं विशेषम् उक्त्वा प्रकृते इदम् इति शब्दविषये एव केचन विशेषाः इतोपि वर्तन्ते, ये ज्ञातव्याः वर्तन्ते, पठनीयाः वर्तन्ते। ते विशेषाः इदं शब्दप्रसङ्गे तत्र अन्वादेशसम्बद्धाः भवन्ति। स चायम् अन्वादेशः कः, कीदृशः इत्येतस्मिन् विषये अस्माभिः अग्रे पठनीयं वर्तते, अथवा कः विशेषः वर्तते इदम् इत्यस्मिन् शब्दे इतोपि तत् ज्ञातव्यं वर्तते। वस्तुतः भवद्भिः रूपाणि श्रुतानि स्युः। अहम् एतेन सह गतवान्, अहम् एनं तत्र प्रापितवान्। एनम् अर्थात् एतम्, एतादृशी विवक्षा भवति तत्र, परन्तु एनम् एतादृशः प्रयोगः भवद्भिः श्रुतः स्यात्। एतयोः सविधे अथवा अनयोः सविधे, एतौ समीचीनौ स्तः, अनयोः एतौ समीचीनौ स्तः, एनयोः सविधे ज्ञानम् अस्ति। अनयोः इति तु श्रुतमेव, एनयोः इत्यपि प्रयोगः कदाचित् श्रुतः स्यात्। एनयोः इति न श्रुतश्चेत् तर्हि एनम् इति तु प्रयोगः भवद्भिः असकृत् श्रुतः स्यात्। एनेन एवमपि पक्षे प्रयोगाः भवन्ति, परन्तु तत्र कश्चन अर्थभेदः भवति। एतम् एनम्, इमम् एनम्, एवमेव तत्र अनयोः एनयोः, अनेन एनेन समानासु एव विभक्तिषु रूपभेदः एषः दृश्यमानः वर्तते, परन्तु कश्चन अर्थभेदः तत्र वर्तते। अतः इमम् एनम् इत्यादीनां रूपाणां भेदः कः, तदर्थमेव अस्माभिः इदानीम् अग्रे विद्यमानेन सूत्रद्वयेन अत्र भवति अवगन्तव्यम्।
तदर्थं सूत्रं तत्र आरभ्यते द्वितीयाध्यायस्य चतुर्थपादस्य 32तमं सूत्रं भवति। तद्धि एवम् इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। इदमः इति प्रथमं पदं वर्तते, इदं षष्ठ्यन्तं भवति। व्याख्याता पदच्छेदविषये किञ्चित् इङ्गितं करोति, पश्यन्तु। अन्वादेशे अश् इति छेदः। तथापि वयं क्रमशः एकम् अपि पदम् अत्र विच्छिद्य पठामः। इदमः इति षष्ठ्यन्तं वर्तते, षष्ठीविभक्तेः एकवचनान्तं वर्तते। अन्वादेशे इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। अश् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अनुदात्तः इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं। तृतीयादौ इति सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। तृतीयादौ इत्यस्मिन् पदे एव प्रकृते विग्रहः द्रष्टव्यः वर्तते। तृतीया आदिः यस्य सः तृतीयादिः तस्मिन् तृतीयादौ इति। समीचीनम्। प्रकृतसूत्रे एव सूत्रार्थः सन्निहितः वर्तते। अस्तु, किं कथयति व्याख्याता अग्रे द्रष्टव्यम्। अन्वादेशे अश् इति छेदः, तद् अस्माभिः पदच्छेदः दृष्ट एव अग्रे। अन्वादेशे इदमः अश् स्यात् तृतीयादिविभक्तौ। नाम अन्वादेशार्थे गम्यमाने अन्वादेशः कः वर्तते, एतस्य विषयस्य स्पष्टता अग्रिमसूत्रे करिष्यते ग्रन्थकारेण। द्वितीयाटौस्वेनः इति सूत्रम् अग्रे पठिष्यते खलु। तत्र अन्वादेशः नाम कः इत्येतस्मिन् विषये कथयिष्यति स्वयं ग्रन्थकारः। समीचीनं। तत्र तदेव अन्वादेशे इदमः अश् स्यात्। इदम् इति यः शब्दः वर्तते तस्य स्थाने अश् इति आदेशः भवति। कदा? तृतीयादिविभक्तौ। तृतीयादयः विभक्तयः यदा परतः भवन्ति तदा स च अनुदात्तः इति स्पष्टः अर्थः। नाम सः अश् इति आदेशः यः भवति सः अनुदात्तः भवति। अनुदात्तः कश्चन स्वरः यश्च नीचैरनुदात्तः इत्यत्र पठितः अस्माभिः, वा न वा? अतः प्रकृते एवं रीत्या सूत्रस्य अर्थः ज्ञातव्यः। उदाहरणानि तु द्रष्टव्यानि वर्तन्ते। मूलेपि यथा सूत्रार्थः उक्तः तस्यापि बुद्धौ स्थितिः भवेत्। यतः अग्रिमं सूत्रं यदि अस्माभिः अवगन्तव्यं तर्हि इदं सूत्रम् अत्र अवगन्तव्यम्। यद्यपि पूर्णतया अधुना अस्य सूत्रस्य अर्थः न ज्ञातः वर्तते, यतोहि अन्वादेशः इत्यस्य सूत्रस्य अर्थः कः भवति इति तु सूक्ष्मतया अग्रिमसूत्रे अस्माभिः तत्र स्पष्टीकरणं करिष्यते। व्याख्याता तु अस्मिन्नेव सूत्रे, नाम अस्य सूत्रस्य व्याख्यायामपि कथयिष्यति। भवतु नाम तर्हि अन्वादेशविषयस्य इदमः अनुदात्तः अशादेशः। नाम इदम् इत्यस्य स्थाने अनुदात्तः अश् इति आदेशः भवति यदा परतः तत्र
विभक्तिः भवति, परन्तु तृतीयादयः विभक्तयः भवेयुः। प्रथमायाः द्वितीयायाः विषये इदं न उच्यते। अग्रिमसूत्रे तु द्वितीयाविभक्तेः विषये अपि कथयिष्यते। एवं खलु। तर्हि तत्र कथयति अग्रे, आशास्ते यं यजमानोऽसौ, उदाहरति। आशास्ते यं यजमानः असौ आयुराशास्ते इति प्रस्तुत्य तदस्मै देवाराधन्ताम् इत्युदाहरणम्। अस्मै इति वर्तते किल, तत्र इदं ङे, इदम् इत्यस्य स्थाने प्रकृतसूत्रेण अश् इति आदेशः क्रियते। अयं षित्, एवं खलु। क्षन्तव्यः। अतः षित्वात् समग्र सर्वस्यापि स्थाने अयम् आदेशः भवति। का स्थितिः जायते? अस्मै, अस्मै इति सिद्ध्यति। नाम इदम् उदाहरणं वर्तते। कथयति? पुनः पश्यन्तु उदाहरणम्। आशास्ते यं यजमानोऽसौ आयुराशास्ते इति प्रस्तुत्य, नाम एवं रीत्या उक्त्वा तदस्मै देवाराधन्ताम् इति इदम् उदाहरणं भवति। अन्वादेशः अत्र गम्यमानः भवति। नाम इदं तादृशम् उदाहरणं वर्तते यत्र अन्वादेशार्थः गम्यते। अन्वादेशः नाम कः? अचिरेण स्फुटी भविष्यति। परन्तु प्रकृते अत्र पङ्क्तिद्वयं यदृश्यते, आशास्ते यं यजमानोऽसौ आयुराशास्ते इति प्रस्तुत्य तदस्मै देवाराधन्ताम् इति पङ्क्तिद्वये द्वितीया या पङ्क्तिः वर्तते तद् अस्मै राधन्तां, तत्र अस्मै इति उदाहरणं भवति। नाम द्वितीयं यद्वाक्यमत्र श्रूयमाणं वर्तते तत्र प्रयुक्तम् अस्मै इति प्रयुक्तः अस्मै इति यः शब्दः वर्तते सः शब्दः उदाहरणत्वेन अत्र स्वीक्रियते। एवं खलु। तत्र राधनम् अर्थात् साधनं राधृसंसिद्ध्यात्यर्थे अपि धातुः भवति। अस्तु, नाम उदाहरणे तावत् इदम् अस्मै इति श्रूयते, तत्र इदमिति शब्दः वर्तते, तस्य इदम् इत्यस्य स्थाने अश् इति आदेशः इदमोन्वादेशेषनुदात्तौ इदमोन्वादेशेषनुदात्तस्तृतीयादौ इत्यनेन अश् इति आदेशः कृतः। स च सत्यम् उदात्तो वा अनुदात्तो नैव, स च अनुदात्तः भवति। सूत्रे एव उक्तमस्ति अनुदात्तः। एवं खलु। कः अर्थः? कथयति अग्रे। तद् आयुरादि नाम आयुः इत्यादिकं यद् वर्तते अस्मै यजमानाय देवाः साधयन्तु इत्यर्थः। राधृसिद्धौ भवति खलु धातुः, तस्मात् ल्युडन्तं राधनम् आराधनम् इति सिद्ध्यति। तत्र लोटि प्रथमपुरुषस्य बहुवचने तावत् राधन्ताम् इति रूपं भवति। अतः वाक्यस्य अर्थः कः? नाम तदस्मै देवा राधन्ताम् इत्यस्य अर्थः कः? कथयति? तद् आयुः आदिः, तद् आयुरादि, आयुः आदिः यस्य तत् आयुरादि अस्मै यजमानाय, नाम आयुः आरोग्यं धनवैभवं सुखम् अस्मै यजमानाय देवाः, ये देवाः सन्ति ते वायुः अग्निः इत्यादयः ये देवाः सन्ति ते साधयन्तु, अस्य तत्सर्वं सिद्धं भवतु, तत्सिद्धौ भवन्तः एतम् अनुगृह्णन्तु इति कथयति। अत्र अस्मै इत्युदाहरणम्, अस्मै इति उदाहरणं भवति। कथयति? इदस्मै इति स्थिते प्रकृतेरशादेशे, नाम प्रकृतिः वर्तते इद इति, नाम इदिति मकारस्य
इत्यदाज्यत्वं भवति। तदनन्तरं प्रकृतेः अशादेशे अनुदात्ते स च अनुदात्तः भवति। अनुदात्ते सति अनुदात्तौ सुप्पितौ इति स्मै इत्यैकारः अनुदात्तः। अशादेशे अनुदात्ते सति अशादेशस्य अनुदात्तत्वे सति पुनः अत्र अनुदात्तौ सुप्पितौ इत्यनेन स्मै इत्यत्र विद्यमानः ऐकारः अपि अनुदात्तः भवति। तदिदं वयं स्वरप्रकरणे ज्ञास्यामः। सम्यक् कथयति तथा च अस्मै इति सर्वानुदात्तः। अस्मै इति पदे यावन्तोऽपि स्वराः दृश्यमानाः वर्तन्ते ते सर्वेपि अनुदात्तरूपाः एव वर्तन्ते इति भावः। कथयति एवम् आभ्याम् इत्यादावपि हलादौ उदाहरणम्। अतः तृतीयादौ इत्युक्तं खलु। तर्हि इदमेव वाक्यं स्वीक्रियतामुपरि अस्ति। आशास्ते यं यजमानोऽसौ आयुराशास्ते इति प्रस्तुत्य तदस्मै देवाराधन्तां यदि द्वौ स्तः तर्हि तदाभ्यां देवाहराधन्तां। बहवः सन्ति यदि तदेभ्यः देवाहराधन्तां तत्र तत्र इदं शब्दस्य स्थाने अशादेशः भवत्येव इति। एवं खलु। इति तु इदमोन्वादेशेषनुदात्तस्तृतीयादौ इत्यस्य उदाहरणम् अत्र उक्तम्। सम्यक्। प्रकृते एका जिज्ञासा तु अस्माकं मनसि उत्पन्ना स्यात् एतावता, भोः अशादेशस्य आवश्यकता वर्तते वा? अन्वादेशे इदम् इति इत्यस्य यः अकारः भवति तस्य एव अनुदात्तत्वम् उच्यताम् इत्यादृशं। नाम यतोहि रूपे तु भेदः न दृश्यते, स्वरे एव भेदः, सोऽपि अन्वादेशार्थे। एवं खलु। तर्हि कुतः प्रकृते अश् इति वक्तव्यं वा, अपेक्षा अस्ति वा इत्यादयः जिज्ञासाः स्युः अस्माकं मनस्सु। परन्तु अचिरेण तासां सर्वासामपि जिज्ञासानां परिहारः भविष्यति। कथयति अग्रे द्वितीयादौ अचि। नाम इदमोन्वादेशेषनुदात्तस्तृतीयादौ इत्यनेन किम् उक्तं? तृतीयादौ। परन्तु इदानीं किम् उच्यते? द्वितीयादौ अचि टौसोः एनादेशस्य विशिष्यविधानात्। नैव अहं तु अग्रे गतवान्, क्षन्तव्यः पूर्वम् आगच्छामि। नैव सम्यक् इतः प्राक्तनपङ्क्तिः का आसीत्? एवम् आभ्याम् इत्यादावपि हलादौ उदाहरणं। सत्यं। नाम हलादिविभक्तिः यदा परतः वर्तते तदापि इदम् उदाहरणं भवति। नाम हलादिः विभक्तिः या परतः वर्तते तदापि अशादेशं भवन्तः चिन्तयन्तु इति भवत्येव इति। कुतः तत्र कथयति कारणं? द्वितीयादौ अचि टौसोः एनादेशस्य विशिष्यविधानात्। यतः अग्रिमं सूत्रं वर्तते, तेन किमुच्यते? द्वितीयादौ अचि परतः किमुच्यते? द्वितीयादौ अचि टौसोः एनादेशस्य। नाम अग्रिमसूत्रं यद् वर्तते तद् द्वितीयाविभक्तिः यदा परतः भवति, अर्थात् औट् अम् औट् शस् त्रयः अपि प्रत्ययाः अत्र अजादयः वर्तन्ते। पुनः ओस् इत्यपि तत्र एकः परिगणितः वर्तते, सोऽपि अजादिः वर्तते। तर्हि तेषां विशेषेण परिगणनम् अग्रे कृतं वर्तते। तेन ज्ञायते यत् प्रकृते भ्यामादौ परतः अपि अयम् अशादेशः भवति इति। यदि सार्वत्रिकः अयम् अशादेशः स्यात् तर्हि अग्रे न सार्वत्रिकः न स्यात् तर्हि द्वितीयाटौस्वेनः इत्येतेषां तत्र पृथक्तया परिगणनं कुतः स्यात्? अतः भ्यामादौ अपि एषः अश् इति आदेशः भवति इति भावः। सम्यक्। अस्तु, एषा काचित् शङ्का आसीत्। नाम भ्यामादौ परतः अपि भवति वा नाम तस्याः निवृत्तिः कृता व्याख्यात्र।
इदानीम् अन्यः कश्चन पक्षः अत्र उपस्थाप्यमानः वर्तते, तद्विषये कथयति, यस्य विषये किञ्चिदहम् आरब्धवान् आसं चर्चां। कथयति, ननु अनुदात्तत्वम् एव अत्र विधीयताम् इत्युच्यते। भोः, अनुदात्तत्वमेव अत्र, अनुदात्तत्वस्य एव अत्र विधानं करोतु, न त्वशादेशोऽपि। अशादेशः किमर्थं क्रियमाणः वर्तते? अस्मै इत्यादि निरूपाणि अशादेशं विना अपि सिद्ध्यन्त्येव खलु। तदेव कथयन्नस्ति अग्रे, त्यदाद्यत्वे हलिलोपे, त्यदाद्यत्वे हलिलोपे च अस्मै आभ्याम् इत्यादि रूपस्य अन्वादेशेऽपि सिद्धेः। नाम तत्र अस्मै आभ्याम् इत्यादीनि रूपाणि एव खलु साधनीयानि। तेषां यः अकारः वर्तते सः अकारस्तु त्यदादिनामः हलिलोपः इत्यादीन् विधीन् कृत्वापि लभ्यते एव अस्माकं सविधे, वा न वा? अशादेशानन्तरमेव अथवा अशादेशविधानादेव अत्र अस्मै इत्यत्र आभ्याम् इत्यत्रापि अभ्यां, पश्चात् तस्य सुपि चैतन्येन दीर्घं कुर्मः, परन्तु उभयत्र मूलावस्थायां तु अ इत्येव खलु लभ्यते। मूलावस्थातः अग्रिमप्रक्रिया यदा क्रियते तदा तु उभयत्रापि अ इत्येव किल लभ्यते। अतः प्रकृते अन्वादेशार्थे गम्यमाने अनुदात्तत्वं विधीयताम्। किमर्थम् अश् इति आदेशः वक्तव्यः? कथयति, सिद्धेः इत्यत आह, नाम भोः तत्र प्रयोजनमस्ति। किमस्ति तद् कथयति अग्रे, अश्वचनं साकचकार्थम्। एवं खलु मूले उक्तम्, अश्वचनं साकचकार्थम्। नाम अकच सहितः यदा इदं शब्दः प्रयुज्यते तत्रापि अ इत्यस्य श्रवणं स्यात्। एवं खलु अकच सहितः, नाम एषः अशादेशः न स्यात् इति चिन्तयन्तु। तर्हि अकच सहितः किम् अस्मै आभ्याम् इति प्रयोगः लप्स्यते वा? अस्मै इति वा आभ्याम् इति वा प्रयोगः लप्स्यते वा? न खलु। तत्र तु इमकेन इति साधितम् अस्माभिः। तत्र तु अकौ इति अनाप्यकः नेदमदसोरकोः इत्यादयः निषेधः प्रवर्तन्ते। तर्हि आभ्याम् इति लप्स्यते वा? न खलु। नाम तत्र अश् सहितपक्षे नाम अकजादेशपक्षे अपि अ इत्यस्य श्रवणं भवेत्। अर्थात् अनेन इति वस्तुतः रूपं भवति, परन्तु अनकेन इति श्रूयेत। आभ्याम् इति भवति, परन्तु अकाभ्याम् इति श्रूयेत। परन्तु यदि एषः अश्न कृतः तर्हि तु हलिलोपः अनाप्यकः इत्यादीनां तु प्रवृत्तिरेव न भवति। तर्हि तु इमकेन इमकाभ्याम् इत्येतस्यैव श्रवणं भविष्यति, अनकेन अकाभ्याम् इत्यस्य श्रवणं न भविष्यति। अतः अकच् सहितं तदेव अकचार्थं साकचकार्थम् इदम् अश्वचनं कृतं वर्तते इति भावः। सम्यक् तदेव कथयति अग्रे, उदाहरणमपि दर्शयति। किम्? इमकाभ्यां रात्रिरधीता अधो आभ्याम् अहरप्यधीतम्। पश्यन्तु अत्र तदेव कथयति, इत्यत्र अन्वादेशे इमकाभ्याम् इति न भवति। इदानीम् एकमपि रूपम् एकैकोऽपि विचारः एतावता इदं शब्दविषये अस्माभिः यः पूर्वं पठितः वर्तते सः बुद्धौ उपस्थितः अस्ति यदि, तदा एव अत्र किम् उच्यमानं वर्तते इत्यस्य अवगमनं भविष्यति। सम्यक्। नाम अशादेशः यदा कृतः सः तु अकच् सहितस्य स्थाने भविष्यति। तेन आभ्याम् इत्येव रूपं भविष्यति।
वा न वा? यदि अश् ग्रहणं न क्रियेत तर्हि इमकाभ्याम् इति रूपं भविष्यति। अकचि अकचः पक्षे अन्वादेशे सत्यपि यत्तु नापेक्षितम्। अस्मिन् वाक्ये इमकाभ्यां रात्रिरधीता अथो आभ्याम् अहरप्यधीतम् इत्यत्र आभ्याम् इति यः प्रयोगः वर्तते सः प्रयोगः अन्वादेशपक्षीयः वर्तते। अकाभ्याम् इति न भवति, तद्दुष्टं रूपम्। आभ्याम् इत्येव अपेक्षितम्। अतः एव नाम अकच् सहितस्यापि अत्र अशादेशः भवतु, तत्तेन आभ्याम् इत्यस्यैव रूपस्य लाभः भवेत्। इमकाभ्याम् इति रूपं न स्यात्। यदर्थं तदर्थम् अकच् सहितस्यापि तत्र आभ्याम् इत्येव प्रयोगस्य लाभार्थम् अत्र अशादेशः विहितः वर्तते, तस्य प्रयोजनम् अस्ति। अन्यथा इमकाभ्यां रात्रिरधीता अथो इमकाभ्याम् अहरप्यधीतम् इति अनिष्टं रूपं भवति स्म। परन्तु वाक्यस्य उत्तरखण्डे नाम अथो इत्यतः आरभ्य इमकाभ्याम् इति रूपं नापेक्षितम्, आभ्याम् इत्येव रूपम् अपेक्षितं। तच्च तदा एव सेत्स्यति यदा तत्र इदकम् इति अकच् सहितस्य स्थाने अश् आदेशः भविष्यति। समीचीनं कथयति तदेव अग्रे कथयति। अत्र नाम एतावता अशादेशस्य प्रयोजनम् उक्तं वर्तते। किमर्थम् अशादेशः इति अग्रे कथयति। अत्र इति प्रश्लिष्टनिर्देशात् क्व प्रायः अश् इत्यत्र अनेकाल्त्वात् सर्वादेशत्वसिद्धेः शित्करणं न कर्तव्यमिति भाष्ये स्पष्टम्। अस्तु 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 अस्तु, अयं भिन्नः विचारः। नाम अश् इत्यत्र शितकरणस्य अपेक्षा नास्ति, प्रश्लेषः स्वीक्रियताम्। नाम तयोः द्वयोः अयोः अर्थात् अकारयोः पररूपम् उच्यताम् सूत्रे इदमोऽन्वादेशे अश् इत्यत्र। अतः प्रश्लेषत्वात् तत्र अकारद्वयं लब्धं भवति। नाम प्रश्लिष्टः अकारः न दृश्यते, तस्य अनेकाल्त्वसम्पादनाय एव तस्य प्रयोजनं भवति, तावदेव। अस्ति तु तत्र द्रष्टुं तु एकः एव अकारः वर्तते, एवं खलु। अनेकाल्त्वात् नाम किम् इति प्रश्लिष्टनिर्देशात् अनेकाल्त्वात् अर्थात् अनेकाल्षित् सर्वस्य सर्वादेशत्वसिद्धेः नाम सर्वादेशत्वस्य सिद्धिः भवति इति कारणात् शित्करणं न कर्तव्यम् इति भाष्ये स्पष्टम्। नाम शित्करणस्य अपेक्षैव नास्ति अत्र इति भाष्यकारः उक्तवान् वर्तते। न तत्र तु भिन्नम् अन्यदपि प्रयोजनं स्यात् प्रश्लेषस्य। केवलायै अर्धमात्रायै नाम अर्धमात्रायाः एव गौरवाद्रक्षणाय प्रश्लेषकल्पना, एतावत् प्रयोजनं केवलं मनसि निधाय तत्र अकारप्रश्लेषस्तु भाष्यकारेण नोक्तः स्यात्। तथापि अन्यदपि प्रयोजनं भवितुमर्हति, भाष्यं द्रष्टव्यम्। एतावदेव अपि प्रयोजनं कदाचित् स्यात्, तदर्थमपि भाष्यं द्रष्टव्यम्। तथापि व्याख्यात्र भाष्यस्य कश्चन विचारः अत्र उक्तः, सः श्रोतव्यः। कदाचित् अपेक्षायां सत्याम् अग्रे सः विचारः उपस्थितः स्यात्। समीचीनम्। इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ इत्यस्य सूत्रस्य मूले उदाहरणानि तु न दृश्यन्ते, परन्तु व्याख्यात्र उदाहरणानि परिचायितानि। अधुना तत्र अन्वादेशसम्बद्धमेव अग्रिमं सूत्रम् अत्र अस्माभिः पठिष्यते, पठ्यमानञ्च वर्तते। सूत्रम् अग्रे वर्तते। किञ्च अन्वादेशविषयोऽपि अस्मिन् सूत्रे अस्माकं स्फुटः भविष्यति। अपि च यानि उदाहरणानि अस्माभिः व्याख्यायाम् इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ इति सूत्रसम्बन्धीनि दृष्टानि, तेषु उदाहरणेषु अपि वयम् अन्वादेशो नाम कः इति अवगत्य अन्वादेशार्थसङ्गतिं
पुनः अपि द्रष्टुं शक्नुमः अपेक्षितं चेत्। स्पष्टतार्थम्। अस्तु, सूत्रं वर्तते अग्रे द्वितीयाटौ स्वेनः इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति द्वितीयाटौस्सु, तदिदं सप्तमी विभक्तेः बहुवचनान्तं भवति। विग्रहम् अचिरेण द्रक्ष्यामः। एनः इति प्रथमान्तं पदं भवति। द्वे पदे अस्मिन् सूत्रे वर्तेते। प्रथमस्य पदस्य विग्रहं पश्यामः। द्वितीया च टाश्च ओश्च द्वितीयाटौ सः तेषु द्वितीयाटौस्सु। सम्यक् त्रयः विषयाः अत्र गृहीताः। द्वितीया अर्थात् द्वितीयासम्बद्धाः प्रत्ययाः अम् औट् शस्। टा च नाम टाश्च अर्थात् टा इति तृतीया विभक्तेः एकवचनान्तम्। ओश्च अर्थात् षष्ठी द्विवचनं, सप्तमी द्विवचनं च। सम्यक्। प्रकृते व्याख्याता कथयति द्वितीया च टाश्च ओश्च द्वितीयाटौ सः तेषु तेषु इति तत्र नाम तदेव इतरेतरयोगद्वन्द्वः भवति अत्र। तेषु इति द्वन्द्वः नाम तेषु नाम इतरेतरयोगद्वन्द्वः अत्र वर्तते। यत् सप्तम्यन्तं पदं प्रथमं पदं सूत्रस्यास्य श्रूयमाणं वर्तते इति भावः। अग्रे कथयति इदमोन्वादेशे इत्यतः इदमः इति अन्वादेशे इति च अनुवर्तते। इदमोन्वादेशे शनुदात्तस्तृतीयादौ इति सद्यः एव सूत्रं यदस्माभिः पठितम्। इदमः अन्वादेशः इति पदद्वयं तत्र अनुवर्तते। अनुदात्तः इत्यपि अनुवर्तते इति तत्र व्याख्यान्तरे सूचितम् अस्ति। अस्तु, अग्रे कथयति एतदस्त्रतसोस्त्रतसौ च अनुदात्तौ इत्यतः एतदः इति अनुवर्तते। इदं सूत्रं तद्धितेषु पठिष्यते। नाम 32 सूत्रं वर्तते खलु इदमोन्वादेशे शनुदात्तस्तृतीयादौ। 34 च सूत्रं वर्तते द्वितीयाटौ स्वेनः। एतन्मध्ये एकं सूत्रं वर्तते एतदस्त्रतसोस्त्रतसौ च अनुदात्तौ। तत् सूत्रम् अस्माभिः तद्धितेषु पठिष्यते। तस्मात् प्रकृते एतदः इत्यस्य अनुवर्तनं भवति। तदाह द्वितीयायामित्यादिना नाम सूत्रार्थः द्रष्टव्यः। द्वितीयायाम् अर्थात् अम् औट् शस् इति वयं जानीमः एव द्वितीया सा भवति इति। टौसोश्च टा ओस् नाम टायाम् ओसि च परतः अर्थात् द्वितीया विभक्तिः यदा परतः भवति अर्थात् अम् अथवा औट् अथवा शस् एते यदा परतः भवन्ति तत्तद् उदाहरणे टा इति विभक्तिः यदा परतः भवति तदा ओस् इति च विभक्तिः यदा परतः भवति तदा द्वितीयायां टौसोश्च परतः मूले पश्यन्तः स्मः वयं सूत्रार्थम् औसोश्च परतः इदमेतदोः इदमिति शब्दः एतद् इति शब्दः वस्तुतः वयं मकारान्तेषु इदम् इति शब्दं पठन्तः स्मः। एतद् शब्दस्तु दकारान्तशब्दनिरूपणावसरे अग्रे आगमिष्यति, परन्तु अस्मिन् सूत्रे एतद् इत्यस्यापि परिगणनं कृतं वर्तते। इदमेतदोः एनादेशः स्यात्। कः आदेशः? एन इति।
अन्वादेशे नाम अन्वादेशे गम्यमाने इति भावः। इति सूत्रार्थः। अग्रे कथयति व्याख्याता अन्वादेशशब्दं व्याचष्टे। अधुना कथयति यत् को नामयम् अन्वादेशः इति। तद्व्याचष्टे नाम तद्व्याख्याति, तस्य व्याख्यानं करोति। कथयति किञ्चिदिति विधातुमिति। मूले पश्यन्तु। सम्यक्तया अत्रैव स्पष्टता अन्वादेशस्य कर्तव्या, यतो हि तद्धितप्रकरणे अस्य पुनरपि अपेक्षा भविष्यति। किञ्च व्यवहारपथे तत्र तत्र एनम् इति प्रयोगः अपि मया प्रयोक्तुं शक्यः इत्यपि अस्माकं स्पष्टता भविष्यति। समीचीनम्। कथयति मूले पश्यन्तु। किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं विधातुं पुनरुपादानम् अन्वादेशः इति अन्वादेशस्य लक्षणं भवति। उपादानम् अर्थात् ग्रहणम्। अर्थात् किञ्चित् कार्यं विधातुम् उपात्तस्य अर्थात् कस्यचित् कार्यस्य बोधस्य प्रवृत्त्यर्थं गृहीतं भवति यत्किमपि तस्य, अथवा किञ्चित् कार्यं विधातुं नाम कस्यचित् कार्यस्य विधानं कर्तुं किञ्चन गृहीतं भवति यत्किमपि, शब्दः वा पदं वा अथवा शब्दार्थो वा, कार्यान्तरं विधातुं नाम अन्यत् किमपि कार्यं कर्तुम् अथवा अन्यस्य कार्यस्य बोधं कर्तुं वा कारयितुं वा पुनरुपादानम् अन्वादेशः नाम पुनः ग्रहणं, पुनः स्वीकारः, पुनः ग्रहणं यद्भवति तद् उपादानं तद् अन्वादेशः इत्युच्यते। समीचीनं। तत्र कथयति यथा नाम उदाहरणं प्रस्तौति। इदानीम् एतावता तु अस्माभिः सद्यः अत्र केवलं लक्षणमेव श्रुतम्। आम्, अन्वादेशः नाम अयं भवति। परन्तु यावता उदाहरणमुखेन नावगच्छामः तावता स्पष्टता न भवति। यथा यथेति कथयति व्याख्याता उदाहरणप्रदर्शने यथा शब्दः। मूले यथा इति प्रयुक्तं नाम यथा नाम उदाहरणे पश्यन्तु इति भावः। उदाहरणम् अग्रे अत्र प्रस्तौमि इति भावः। कथयति उदाहरणप्रदर्शने यथा शब्दः इत्युक्तम्। अस्तु, अग्रे पश्यामः, मूले पश्यामः। अनेन व्याकरणम् अधीतम् एनं छन्दोऽध्यापय इति अनयोः पवित्रं कुलम् एनयोः प्रभूतं स्वम्। तर्हि अनेन व्याकरणम् अधीतम्। अत्र तदेव किञ्चित् कार्यं विधातुम् उपात्तस्य। किञ्चित् कार्यं विधातुं नाम कार्यस्य विधानं वा अथवा कस्यचित् विषयस्य बोधनं वा इत्यपि अर्थः तत्र भवितुम् अर्हति। तर्हि अनेन व्याकरणम् अधीतं नाम अत्र व्याकरणस्य अध्ययनं किञ्चित् कार्यं वर्तते। तत् विधातुं नाम व्याकरणस्य अध्ययनं विधातुम् उपात्तस्य गृहीतस्य, कः गृहीतः? कश्चन अयम्, इदं शब्दवाच्यः गृहीतः वर्तते। एनं छन्दोऽध्यापय। तर्हि तत्र नाम
लक्षणं पश्यन्तु विधातुम् उपा नाम कार्यान्तरं विधातुम् उपादानं नाम इदानीं कार्यान्तरं किं वर्तते छन्दसः अध्ययनम् अध्यापनं तदर्थं तस्य ग्रहणं कस्य इदं पदवाच्यः यः वर्तते सम्यक् अतः तत्र एनम् इति एन इति आदेशः इदं शब्दस्य स्थाने भवति एतम् उदाहरणं वयं पुनः एकवारं अर्थपूर्वकं पुनः एकवारं संस्मृत्य अग्रिमं विषयम् अत्र पठिष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र 14 पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः